दशकं 67 भगवानिन् तिरोधानं पिरगु आविर्भावम् स्फुरत्परानन्दरसात्मकेन त्वया समासादित भोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्षः निलीयते सौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वा कलिताभिमानाः निरीक्ष्य गोविन्द तिरोहितो भूः राधाभिधां तावदजातगर्वाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहितेऽथ त्वयि जाततापाः समं समेत कमलायताक्षः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारम् हा चूतः चम्पककर्णिकार हा मल्लिके मालतिबालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादितास्त्वत्प्रवणाविलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्यकाचित् तापं सखीनां द्विगुणीचकार त्वदात्मिकास्ता यमुनातडान्ते तवानुचक्रु किल चेष्टितानि विजित्य भूयोऽपि तथैव मानाद् त्वया विमुक्तां ददृशुश्च राधाम् ततः समं ता विपिने समन्दात् तमोवतारावधि मार्गयन्त्यः पुनर्विमिश्रा यमुनातडान्ते वृषं विलेपुश्च जगुर्गुणांस्ते तथा व्यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनात्मा त्वं प्रादुरासीत् अयि मन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानीं किं न चक्रु प्रमदादिभाराद् सत्वं गदात् पालय मारुतेश।